हनुमान् श्रीपदो वायुपुत्रो रुद्रो लघोजरः अमृत्य वीरवीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणः शूरो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशकः शिवः शर्वत्परो व्यक्तो व्यक्ता व्यक्तो धराधरः पिङ्गकेश पिङ्गरोमा श्रुतिगम्यः सनातनः अनादिर्भगवान् देवो विश्वहेतुर्जनाश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणप्रकृतिस्थिरः विश्वम्भरो विश्वमूर्तिर्विश्वरूपो।